संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने कई शब्दों के सातों विभक्तियों के रूपों का अभ्यास किया। इस पाठ में सर्वनाम शब्दों का अभ्यास करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां हार्दं स्वागतम्। पूर्वतनेषु पाठेषु वयं विभिन्नानां शब्दानां सप्तविभक्तीनामपि रूपाणि कीदृशानि भवन्ति इति ज्ञातवन्तः। वाक्येषु तेषां प्रयोगम् अपि कृतवन्तः। अस्मिन् पाठे विशेषतया वयं केषाञ्चित् सर्वनाम्नां विषये ज्ञानं प्राप्नुमः। तर्हि कानि सर्वनामानि? सर्वादीनि सर्वनामानि। सर्व इत्यादीनि कानिचित् सर्वनामानि इति कथ्यन्ते। यद्यपि अनेकानि सर्वनामानि सन्ति, तथापि वयं केषाञ्चिदेव अभ्यासं कुर्मः। सर्व, अस्मद्, युष्मद् आदि सर्वनाम शब्द हैं। दूसरे शब्दों की ही तरह इन शब्दों का भी प्रयोग 7 विभक्तियों में होता है। सर्व, तद्, एतद्, किम्, भवत्, अस्मद्, युष्मद्। सर्व, तद्, एतद्, किम्, भवत्, अस्मद्, युष्मद्। एतावतां सर्वनाम्नां विषये वयमिदानीं विशेष अभ्यासं कुर्मः। तत्र आरम्भे तद् शब्दानां रूपाणि वयं जानीमः। तद् इति दकारान्तः शब्दः। तस्य शब्दस्य पुल्लिङ्गे एवं रूपाणि भवन्ति। अत्र मुद्रितानि सन्ति। उच्चैः वदामः। सः, तौ, ते। वदन्तु। सः, तौ, ते। अन्यानि रूपाणि अपि वदन्तु। तं, तौ, तान्। तेन, ताभ्यां, तैः। तस्मै, ताभ्यां, तेभ्यः। तस्मात्, ताभ्यां, तेभ्यः। तस्य, तयोः, तेषाम्। तस्मिन्, तयोः, तेषु। तस्मिन्। पुनः वदन्तु। तस्मिन्, तयोः, तेषु। तद् शब्दस्य पुल्लिङ्गरूपाणि एतानि। स्त्रीलिङ्गे एवं रूपाणि भवन्ति। सा, ते, ताः। वदन्तु। सा, ते, ताः। तां, ते, ताः। तया, ताभ्यां, ताभिः। तस्यै,
तद् शब्दस्य रूपाणि वयम् इदानीं ज्ञातवन्तः। वाक्ये तेषां प्रयोगः करणीयः। कस्याः विभक्तेः प्रयोगः कुत्र करणीयः इत्यपि वयं जानीमः एव। इदानीं तद् शब्दस्य रूपाणि उपयुज्य वाक्यानि वदामः। भवती एकं वाक्यं वदतु। तौ पाठं पठतः। ते पाठशालां गच्छन्ति। तेभ्यः क्रीडा रोचते। उत्तमं। भवती वदतु। तयोः ग्रन्थयोः लेखकः कः? तेषां छात्राणां गृहाणि दूरे सन्ति। जननी तौ आह्वयति। समीचीनम्। उपविशतु। तस्मिन् वृक्षे काकः अस्ति। समीचीनम्। ताभ्यां बालकाभ्यां धनं स्वीकरोमि। तेन सह बालिका क्रीडति। तेन सह शालां गच्छामि। उत्तमम्। तं बालकं पश्यामि। पश्यामि। पुनः वदतु। तं बालकं पश्यामि। सः बालकः क्रीडति। उत्तमम्। तस्य नाम गोविन्दः। तेभ्यः पारितोषिकं ददामि। तस्मै पुस्तकं ददामि। समीचीनम्। तेषां गृहं कुत्र अस्ति? उत्तमं। किन्तु प्रश्नः न वा? तेषां गृहं कुत्र अस्ति? पुनः वदतु। तेषां गृहं कुत्र अस्ति? तस्मिन् पाठे नीतिः अस्ति। तेषु गृहेषु के निवसन्ति? उत्तमम्। इदानीं तद् शब्दस्य स्त्रीलिङ्गरूपाणि उपयुज्य वाक्यानि वक्तव्यानि। भवती वदतु। सा मां पृच्छति। ते देवालयम् आगच्छतः। आगच्छतः। अहं तया सह क्रीडामि। समीचीनम्। सा ते आह्वयति। अहं तां बालिकाम् आह्वयामि। आह्वयामि। पुनः वदतु। अहं तां बालिकाम् आह्वयामि। तस्याः पुस्तके चित्रम् अस्ति। समीचीनम्। तासु शालासु छात्राः पठन्ति। तस्यै धनं ददामि। ताः शालां गच्छन्ति। ते फलं खादतः। तस्याः गृहं कुत्र अस्ति? तासां वस्त्रं सुन्दरम् अस्ति। तस्याः गृहे वृक्षः अस्ति। ताभ्यां सह अहं क्रीडामि। तस्याः शाला कुत्र अस्ति? समीचीनम्। तयोः माता नलिनी। तस्यै पुस्तकं ददामि। अहं ताः पृच्छामि। उत्तमम्। तद् शब्दस्य नपुंसकलिङ्गरूपेषु अधिकं परिवर्तनं किमपि नास्ति। केवलं प्रथमा विभक्तौ द्वितीया विभक्तौ च परिवर्तनम् अस्ति। यथा तत् ते तानि, तत् ते तानि। अन्यानि सर्वाणि रूपाणि पुल्लिङ्गरूपाणि यथा सन्ति तथा एव भवन्ति। वाक्ये प्रयोगः अपि सरलः। तत् पुस्तकम्, तानि पुस्तकानि, अहं तानि गृहाणि गच्छामि। एवं अन्यासु विभक्तिषु अपि प्रयोगः भवति। अब आप समझ गए होंगे कि तद शब्द का पुल्लिंग, स्त्रीलिंग और नपुंसक लिंग के रूप कैसे बनते हैं। वयं तद् शब्दस्य रूपाणि जानीमः चेत् एतद् शब्दस्य रूपाणां ज्ञानम् अत्यन्तं सुलभम्। तद् शब्दस्य रूपाणां पूर्वं एकारं योजयामः चेत् एतद् शब्दस्य रूपाणि ज्ञातानि भवन्ति। एवं भवन्ति रूपाणि एषः, एतौ, एते, पुल्लिङ्गरूपाणि एतानि।
वदन्तु एकवारम्। एषः, एतौ, एते, एतम्, एतौ, एतान्, एतेन, एताभ्याम्, एतैः, एतस्मै, एताभ्याम्, एतेभ्यः, एतस्मात्, एताभ्याम्, एतेभ्यः, एतस्य, एतयोः, एतेषाम्, एतस्मिन्, एतयोः, एतेषु। स्त्रीलिङ्गरूपाणि कथं भवन्ति इति अत्र एव दर्शितम् अस्ति। वयम् इदानीम् एतेषां रूपाणां प्रयोगं कृत्वा वाक्यानि वदामः। आरम्भं करोतु। एषः गीतं गायति। एतेन सह सम्भाषणं करोमि। एतौ पाठं पठतः। समीचीनम्। एतस्याः गृहे दूरदर्शनम् अस्ति। एताः कुत्र गतवत्यः? एतेन पत्रं लिख्यते। उत्तमम्। एतस्मात् पत्रं स्वीकरोमि। उत्तमम्। एताभ्यां पाठः पठितः। एताभिः सह अध्ययनं करोमि। एतस्यै मधुरं रोचते। एते कुत्र गच्छतः? एतस्याः गृहं विजयनगरे अस्ति। उत्तमम्। एतेषु गृहेषु मम बान्धवाः निवसन्ति। एतासु सञ्चिकासु पत्राणि सन्ति। एषा मम सखी। उत्तमम्। एतयोः गृहयोः द्विचक्रिका अस्ति। एताभ्याम् अस्ताभ्यां कार्यं करोमि। एतत् शब्द का प्रयोग तीनों लिंगों में कैसे होता है ये भी आप जान गए होंगे। वयं प्रश्नकरणसमये किं शब्दस्य रूपाणाम् उपयोगं कुर्मः। अतः इदानीं प्रथमं तस्य शब्दस्य रूपाणि जानीमः। पुल्लिङ्गे एवं रूपाणि भवन्ति। कः, कौ, के। वदन्तु। कः, कौ, के, कहं, कौ, कान्, केन, काभ्यां, कैः, कस्मै, काभ्यां, केभ्यः, कस्मात्, काभ्यां, केभ्यः, कस्य, कयोः, केषाम्, कस्मिन्, कयोः, केषु। पुल्लिंग रूपाणि एवं भवन्ति। स्त्रीलिंगे रूपाणि एवं भवन्ति। का, के, काः। वदन्तु। का, के, काः, कां, के, काः, कया, काभ्यां, काभिः, कस्यै, काभ्यां, काभ्यः, कस्याः, काभ्यां, काभ्यः, कस्याः, कयोः, कासां, कस्यां, कयोः, कासु। नपुंसकलिंगे तु केवलं प्रथमा विभक्तौ द्वितीया विभक्तौ च परिवर्तनं भवति। यथा किं, के, कानि, किं, के, कानि। अन्यासु विभक्तिषु पुल्लिंग रूपाणि यथा भवन्ति तद्वदेव रूपाणि भवन्ति। इदानीं किं शब्दस्य उपयोगं कृत्वा अस्माभिः सर्वैः अनेकानि वाक्यानि वक्तव्यानि। भवती वदतु। सः किं जानाति? का तत्र उपविष्टवती? के ते? समीचीनम्। तस्मिन् पुस्तके चित्रम् अस्ति। केषु ग्रामेषु धनिकाः सन्ति? कानि तानि? कस्मात् धनं स्वीकृतवान्? कः सह गच्छति? अहं कं पृच्छामि? अहं कया सह क्रीडामि? कस्य नाम गोविन्दः? कस्मात् आपणात् पुस्तकम् आनयामि? समीचीनम्। दशरथस्य पुत्राः के? लता कस्याः गृहं गतवती? कस्मात् वृक्षात् फलं पतति? इदानीं
कस्मिन् देशे क्रिकेट् क्रीडा अस्ति? कस्य मित्रं रमेशः? एतद् वाक्यं काः उक्तवत्यः? समीचीनं। किं शब्दस्य सर्वाणि रूपाणि वयम् इदानीं सम्यक् ज्ञातवन्तः। किम यह एक प्रश्नवाचक सर्वनाम शब्द है। इसका प्रयोग भी आप लोगों ने जान लिया है। वयम् इदानीम् एकं सुभाषितं शृणुमः। वृत्तं यत्नेन संरक्षे वित्तमेति जयाति च। वृत्तं यत्नेन संरक्षे वित्तमेति जयाति च। अक्षीणो वित्ततक्षीणो अक्षीणो वित्ततक्षीणो वृत्ततस्तु हतो हतः। वृत्ततस्तु हतो हतः। वृत्तं यत्नेन संरक्षेत् वित्तमेति जयाति च। अक्षीणो वित्ततः क्षीणो वृत्ततस्तु हतो हतः। वृत्ततस्तु हतो हतः। अस्मिन् सुभाषिते चारित्र्यस्य महत्त्वं वर्णितम् अस्ति। जीवने सच्चारित्र्यस्य अत्यन्तं महत्त्वम् अस्ति। अतः सुभाषितकारः वदति यत्नेन प्रयत्नेन अस्माभिः वृत्तं नाम चारित्र्यं रक्षणीयम् इति। तर्हि धनस्य विषये कः विचारः? सुभाषितकारः वदति वित्तम् आयाति याति च। लक्ष्मीः संपत् तस्याः स्वभावः अत्यन्तं चञ्चलः। अतः वित्तं कदाचित् आगच्छति कदाचित् गच्छति। अतः यदि कश्चन जनः वित्तात् हीनः भवति तर्हि सः क्षीणः इति चिन्तयितुं न शक्यते। वित्ततः क्षीणः वस्तुतः अक्षीणः। परन्तु यः चारित्र्यात् हीनः भवति सः वस्तुतः हीनः। वृत्ततस्तु हतः हतः एव। यस्य वृत्तं चारित्र्यं नष्टं भवति सः वस्तुतः नष्टः एव। अतः चारित्र्यम् अस्माभिः प्रयत्नेन रक्षणीयम्। सुभाषित का अर्थ हमें अपने चरित्र की रक्षा यत्नपूर्वक करनी चाहिए। मनुष्य के पास धन तो आता जाता रहता है। जो व्यक्ति धनहीन हो जाता है उसे अधिक चिंता नहीं करनी चाहिए, किंतु चरित्र से हीन व्यक्ति कहीं का नहीं रह जाता है, अर्थात उसका संपूर्ण जीवन ही व्यर्थ हो जाता है। पूर्वं मिथिलाञ्चले विद्यापतिः नाम कश्चन निर्धनः आसीत्। सः शिवभक्तः। प्रतिदिनं गङ्गायां स्नानं कृत्वा शिवपूजनं करोति स्म। समग्रं दिनमपि पूजा भजनम् इत्यादिभिः एव यापयति स्म। तस्य पत्नी अत्यन्तं कोपशीला। सा सर्वदा पतिं निन्दति। भवान् आदिनं शिवस्य पूजां करोति, किन्तु शिवः किं करोति?
अस्माकं दारिद्र्यं न निवारयति। भवान् शिवं प्रार्थयतां दारिद्र्यं दूरीकरोतु इति वदति स्म, परन्तु विद्यापतिः कदापि तादृशीं प्रार्थनां न कृतवान्। फलापेक्षां विना एव पूजा करणीया इति तस्य सिद्धान्तः। विद्यापतेः भक्तिं ज्ञात्वा शिवः सन्तुष्टः जातः। सः एतावान् सन्तुष्टः यत् स्वयं स्वरूपपरिवर्तनं कृत्वा कर्मकररूपेण सः विद्यापतेः गृहम् आगतवान्। तस्य सेवां कर्तुम् आरब्धवान् च। शिवस्य रूपम् अज्ञात्वा विद्यापतिः तस्य पत्नी च तेन सह सामान्य कर्मकरेण सह इव व्यवहारं कुरुतः। कानिचन दिनानि अतीतानि। कदाचित् विद्यापतिः ग्रामान्तरं प्रति प्रस्थितः। तेन सह सेवकः अपि प्रस्थितः। पादाभ्यां तौ सुदूरं गतवन्तौ। बहुदूरगमनानन्तरं विद्यापतिः श्रान्तः जातः। तस्य पिपासा अभवत्। सः कर्मकरम् उक्तवान्, कुतश्चित् जलम् आनयतु इति। कर्मकरः नाम शिवः सर्वत्र अन्वेषणं कृतवान्, किन्तु कुत्रापि जलं नासीत्। विद्यापतेः पिपासा अस्ति इति ज्ञातवान्। अतः सः शिवः स्वजटाजूटात् गंगां बहिरानीय सः जलमानीय विद्यापतये दत्तवान्। विद्यापतिः तद् जलं पीतवान्। तस्य आश्चर्यं जातं, यतः साक्षात् गंगा जलस्य रुचिः आसीत् तस्य जलस्य। सः पृष्टवान्, कुतः जलम् आनीतवान् इति। कर्मकरः उक्तवान्, समीपे एकं सरः अस्ति, ततः आनीतवान् इति। विद्यापतिः उक्तवान्, न, एतद् असत्यं, यतः एतद् गंगाजलम् अस्ति इति। तदा कर्मकरः उक्तवान्, न, समीपे काचित् नदी अस्ति, ततः आनीतवान् इति। एतदपि असत्यं, मम ज्ञानानुसारम् अत्र समीपे कुत्रापि नदी नास्ति। भवान् असत्यं वदति, सत्यं वदतु इति पुनः पुनः पृष्टवान्। तदा कर्मकरः निरुत्तरः जातः। इदानीं विद्यापतिः निश्चितवान्, निश्चितरूपेण अयं सामान्यः कर्मकरः न। सः उक्तवान्, यावत् भवान् सत्यं न वदति तावदहं जलमपि न पिबामि इति। इदानीं तु निरुपायः सन् शिवः सत्यं विचारम् उक्तवान्। विद्यापतेः महत् आश्चर्यं जातं। स्वीय इष्टदेवः एव एवमागतः इति सः अत्यन्तं सन्तुष्टः, किन्तु कर्मकररूपेण इति सः खिन्नः अपि जातः। सः पुनः पुनः शिवं क्षमां प्रार्थितवान्। शिवः उक्तवान्, चिन्ता मास्तु, भवतः भक्त्या प्रसन्नः अहं कर्मकररूपेण सेवां कर्तुमेव अत्र आगतवान्। अग्रेपि एवमेव स्थास्यामि, परन्तु यावत् भवान् एतद् रहस्यं न उद्घाटयति तावत् अहम् अत्र स्थास्यामि इति। विद्यापतिः अङ्गीकृतवान्। अनन्तरं शिवः तेनैव सह आसीत्। तौ ग्रामम् आगतवन्तौ। कदाचित् विद्यापतिः बहिर्गतवान् आसीत्। पत्नी कर्मकरं किमपि कार्यम् उक्तवती। सः समये न कृतवान् इति सा कुपिता अभवत्। तं सम्मार्जन्या ताडितवती। तस्मिन्नेव समये विद्यापतिः गृहं प्रविष्टवान्। स्वीयं देवं ताडयन्तीं पत्नीं दृष्ट्वा कुपितः सः तां निन्दितवान्, दुष्टे, कीदृशम् अकार्यं कृतवती, एषः कः जानाति किं, भगवान् ईश्वरः इति। पत्नी पश्चात्तापम् अनुभूतवती, किन्तु शिवः स्ववचनानुसारं ततः गतः एव।
विद्यापतिः अत्यन्तं खिन्नः जातः। तदनन्तरं सः शिवस्य ध्यानमेव कुर्वन् शिवस्य भक्तिगीतानि रचयन् कालं यापितवान्। अन्ते सः मैथिलकोकिलः इत्येव प्रसिद्धः जातः। कथायाः अर्थः ज्ञातः वा? धन्यवादः। नमो नमः। इसी के साथ ये पाठ समाप्त होता है। अगले पाठ में फिर मिलेंगे, तब तक धन्यवाद।